वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। सरदा सरदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ओं गं गणपतये नमः। सद्गुरवे नमः। శ్రీ మహాసరస్వత్యై నమః. శ్రీమాత్రే నమః. ఓం నమ శివాయ. శివానందలహరి. నేడు మనం కేటాయించుకున్నటువంటి శ్లోకాలు 64 నుంచి 72వ శ్లోకం వరకు అమ్మ. పారాయణ ఆరంభించుకుందాం. वक्षस्थाडनमन्तकस्य कठिनापस्मारसम्मर्दनं भूभृत्पर्यटनं नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किं वोचितम् मच्चेतो मणिपादुकाविहरणं शम्भो सदाङ्गीकुरु। श्रीमात्रे नमः. ओं नमः शिवाय. वक्षस्थाडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृता श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम्। श्रीमात्रे नमः. ओं नमः शिवाय. क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया। श्रीमात्रे नमः. ओं नमः शिवाय. बहुविधपरितोषबाष्पपूरः स्फुटपुलकाङ्कितचारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये। श्रीमात्रे नमः. ओं नमः शिवाय. अमितमुदमृतं मुहुर्दुहं तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम्। श्रीमात्रे नमः. ओं नमः शिवाय. जडता पशुता कलङ्किता
कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौळे भवदाभरणस्य नास्मि किं पात्रम् श्रीमात्रे नमः ओं नमः शिवाय अरहसि रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति श्रीमात्रे नमः ओं नमः शिवाय आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपून्विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराजलक्ष्मीम् श्रीमात्रे नमः ओं नमः शिवाय ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशं भित्वा महाबलिभिरीश्वर नाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिव ते कृतार्थाः श्रीमात्रे नमः ओं नमः शिवाय सद्गुरवे नमः शुभं भूयात्।